श्रीविश्वेशतीर्थश्रीपादैः स्वप्नसूचित श्रीविष्णुसहस्रनामस्तोत्रपादाय श्री ब्रह्मात्रस्य श्री भगवान् वेदुर्यन्दः श्रीविश्वरूपे श्रीमहाविष्णुदेव

इंद्रियों वहाँ महोत्साहो वहाँ बलहाँ महाबुध्धर वहाँ इंद्रियों वहाँ शक्तियाँ महाद्विधि अनर्देश्य वकुश्रीमा नमी आत्मा महाद्रष्टक महेश्रासो महीपरता श्रीनिवास सतांगद्विधि अनिरुद्धसरानंदोगो इंदोगो विदांपति ही मरीचरेदा मनो हमस्सु

अग्रणी ग्रामणी श्रीमान्यायो नेता समीरण सहस्रमूर्ध विश्वात्मा सहस्राक्ष सहस्रपा तो आवर्तनो निवृत्तात्मा समृद संभ्रमरधन कह संवर्तको वह निरणिरोधरणीधर सुप्रसाद प्रसन्नात्मा विश्व विश्व थिव विभु सत्कता सत्कृत साधुर्जन्म नारायणो नर असंख्येय

प्रतिष्ठितः स्कन्दस्कन्दधरोधयो वासुदेवो बृहद्भानुरालिदेवः पुरन्दरः अशोकस्तारणस्तार शूरश्शोरनेश्वरः मनुकुलशतावर्तः पद्मिपद्मनिभेक्षणः पद्मनाभूरविन्दाक्ष पद्मगरभरीरक्त महद्विरुद्धो वृद्धा तु अतुलशरभो भीमसमयग्नो हवरहरिः

कर्मदा व्यवसायो व्यवस्थानसंस्थानस्थानतो ध्रुवः परः परमस्पष्टस्तुष्ट स्पुष्ट सुभेक्षणः रामो विरामो विरजो मार्गो क्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुष प्राणतः प्रणवशत्रुघ्नो शत्रुघ्नो व्याप्तो वा य रधुक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षोश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानुप्रमाणं बीजमो अर्थो नो महाकोशो महाभो गो महाधनः अनर्विणस्तविष्टो भो धर्मक्षत्री क्षमक्षामः महेदश्च क्रतुस्सत्तं सुताङ्गतिः सर्वदर्शीतिमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुहृतस्सुमुख सूक्ष्म सुघोषस्य गतसुहृत मनोहरोति तक्रोधो वीरवारविदारणः स्वापन स्वर्गों के आपी नहीं कादवानी ककरमखटे वट्ठरों वट्ठरों वच्चे रत्नगर बहुत ही श्वरा हा धर्मक्रेत धर्मक्रेत धर्मी सदाशक्षरमक्षरमी ताविग्ना आदिदेवो महादेवो देवेशो देवरो गोपकरगोप्ता ज्ञानगम्यः पुरातनः शरीरीभूतपृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुतिः पुरुसत्तमः विनयोदयः सत्यसन्धोदाचारः सात्त्वताम्पतिः देवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महोदयोऽकः अधो महारोजितामित्रप्रमोदनः आनन्दो नन्दनो नन्दसधरमात्रिविक्रमः महर्षः कपिलाचार्यः कृतज्ञो मेधिनेपतिः त्रिपदस्तदशाध्यक्षो महाशङ्गकृतान्तकृत महाबराहो गोविन्दश्रुषेणः कनकाङ्गदीः गुह्यो गभीरोगुप्तश्चक्रगला वेधास्वाङ्गोदितः कृष्णो दृढसङ्कर्षणोच वरुणो वरुणो वृक्षपुष्कराक्षो महामनाः फलवान् बलहानन्दी वनमालि हलाविदः आदित्यो ज्योतिरादित्यस्य सहिष्णुरगतिसप्तमः खण्डपरशुरता रुणोद्रविणः प्रदः प्रक्सर्वदृग्यासो वाचस्पतिरयो निजः त्रिसामासामघृत्सामनिर्वाणम्भेषु भिषक संन्यासकृशान्तो निष्ठा शान्तः परायणं शुभाङ्गशान्तितः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपत्र गोप्ता वृषभाक्षो वृषप्रिय अनिवरती निवृत्तात्मा संक्षेपता क्षेम शिव श्रीवत्थ श्रीवास श्रीपति श्रीमतांबर श्रीद श्रीनिधि श्री विभाव सक्षर संगता नंदो नंदरे जो तरह गणी स्वर है विजिता आत्मा विधे आत्मा सत्कीर तेस्तिन न समस्या है मुदिरणा सरवत तस्तक्षुरानी रश्शवत तिरा है भोजयो भोजनों भूतर विशोगस्शोगराशना हां

ब्रह्मन् ओ ब्रह्मक्र ब्रह्मा ब्रह्म प्रभावित ब्रह्मना हा ब्रह्मा विभ्रामनो ब्रह्मी ब्रह्मनो ब्रह्मा अप्रिय हा महाक्रमो महाक्रमा महादेवा महोदगा महाकप्रमा यज्ञा महायज्ञो महाविही तवे अप्रिय पूर्ण पूरयता मनोतवर्थक वसुरेता वसुप्रसुप्रसुदेव वसुस मना सत्कृत सत्ण शूरसे नोश्रेष्ठ संवास सुयाम भूता वाचो वासुदेव सर्वास निलोन दर्प दर्प्तरो पराजिता विश्वमूर्तर महामूर्तरीप्तमूर्तिरमूर्तिमान अनेकूर्तरोतिश्शता एकोनेकस्य माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्ददाः वीरः विषमः शून्यो कृतशीरचरश्चलः पवानी मानदो मान्यो लोकस्वामी त्रिलोकल्कर सुमिरा मिरा जोति सत्यमिरा जो जो धरा धरा प्रग्रहो निग्रहो निकल्शुंगो गदाग्रजा हात चत्रमो देशचत्र भाव स्त्रोविहस्तचत्र गति हे तत्रा आत्मा तत्रा भाव स्त्रो येदलिदेकपात समावर्तो निवृत्तात्मा दुर्जयो दुर, दिक्रमा दुर्लभो दुर्गमो दुर्गो दुर शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तु वरजनः इन्द्रकर्मा महाकर्मा कृतकोचनहारको वाचन जयन्तस्य सर्ववागीश्वरेश्वरः महाकृतो महागरतो महाभूतो महानिधि ही कुमुदा कुंडला कुंडला पराजन्य पावनों निला है अमृता अम्शो अमृता वपसरा वगने सरा वतो मुख हर सुलभसुरुता सिधर शत्रुदशा शत्रुता पना हानि ग्रोधों जंबरों सप्त दिल पर सप्तेरा सप्तवा है ना

மோ வீத்தல புண்ணீர் உதாரண புண்ணோஸ்வப்னா வீரனப்ப

ेवनस्रष्टा शकेशः प्रापनाशनः शङ्कन्दके चक्रेक्षोहरणा युधा सर्वप्रहरणा युध ॐके चक्रे च नन्दके श्रीमान्नारायणो विश्व वासुदेव रक्ष वनम आदिगधी शीशंक्री चंदक्रीमायण विष्णु वासुदेव रक्ष श्रीवासुदेव रक्ष नमती श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानमे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानमे श्रीरामनाम वरान ॐ नमैति अच्युतानन्दगोविन्दनामोच्चारणभेषदा नश्यन्ति सकला सत्यं सत्यं वदाम्यहम् अच्युताय नमः Ananta ya namaha, Govinda ya namaha, Achyuta namaha, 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 Ananta ya namaha. అనంతయ నమ గోవిందాయ నమ అచ్యుత అనంతయ నమ గోవిందాయ నమ అచ్యుత అనంతయ నమ గోవిందయ నమ అచ్యుత అనంతయ నమ గోవిందయ నమ అచ్యుత అనంతయ నమ గోవిందాయ నమ అచ్యుత ಯ ನಮಃ ಗೋವಿಯ ನಮಃ ಅಚ್ಯುತ ನಮಃ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ ಅಚ್ಯುತ ಅನಂಥ ಗೋವಿಂದಯ ನಮಃ అచ్యుత అనంతయ నమ గోవిందా నమ అచ్యుత అనంతయ నమ గోవిందా నమ అచ్యుత అనంతయ నమ గోవిందా నమ శ్రీరామ జయ రామ జయ జయ రామ రామ శ్రీరామ జయ రామ జయ జయ రామ రామ श्रीराम दय रामदय जय राम राम श्रीराम दय जय जय राम राम श्रीराम दय राम जय जय राम राम श्रीराम दय राम जय जय राम राम श्रीराम दय जय जय राम राम யராமயராமயராமய <Sýra> <ra madhaya> <marama> दुर्वारदेवारिनिकाय कालं संसार सुन्दोरपरन्दकूलं कृष्णाप्रदत्ताक्षयसुण्डुकूलं भवार्स्योत्तरणानुकूलं तमादनीलं धृतये ममालम् भैष्मीभिलोलं भुवनेकपालं भक्तालपालं प्रणमामि बालम् उलूखलं धामवरेण बध्वाकर्षन् भवान् भूमे भून्यपाते चलं हरे विद्य अपारे क्षीरोधे प्रथमतनसंसादि सुधा हरिणैवा गृह्णाचुरसुमतितां किं तसुगवां पयः पायं पायं रुचिरनवनीदन्त समदन् प्रपेदे नो तृप्त्यम्बत भगवतः पश्यत कृपां नमामि कृष्णं प्रपिलुप्तृष्णं स्मरामि बालं मनसा सुबालं हजामि देवं दुतो कदा दयाविरां दितं पञ्चमे स्वीयपर्याय कृष्णसेवा महोत्सवे विश्वेशतीर्थयतिना रचितं प्रबुञ्जकं तपस्वाध्यायशुश्रूषा कृष्णपूजार्थं मुनिं विश्वेशमिष्टदं वन्दे परुराट् चक्रवर्तिनं श्रीकृष्णार्पणमस्तु